वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। स्वतः सिद्धं शुद्धस्फटिकमणिभूभृत्प्रतिभटम् सुदासद्रीचीभिर्द्युतिभिरवदातत्रिभुवनम् अनन्तैस्त्रय्यन्तैरनुविहितहेषाहलहलम् हताशेषावद्यं हयवदनमीडीमहिमहः समाः।